भगवत्तरः अयं मे विश्ववेशजोयगं शिवाविमर्शनः एते सहस्रमयुतं पाशा मृत्योमर्त्याय हन्तवे रुद्राय विष्णवे मृत्युर्मे पाय प्रणन्तुं स्तोतुं वा कथमकृत पुण्यप्रभवति नमामि भगवत्पादं शङ्करं लोकशङ्करम् अपार करुणा सिन्धुं ज्ञानदं शान्तरूपिणम् श्रीचन्द्रशेखर गुरुं प्रणमामि मुदान्वहम् मुक्तिसाधकं कलाधरागलं शकं विनाशिलोकरक्षकम् अनायकैकनायकं क्रियाशिदेवदैत्यकं नदाशुभाशुनाशकं नमामि तं विनायकम् नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते भूषिते जगत्स्थिते जगन्माता महालक्ष्मी नमोऽस्तुते सूर्याय च सूर्याय च नमः पर्ण्याय च वर्णशद्याय च नमो भगुरुमानाय प्रकीर्ते च नमो वक्किरिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजन्मकेभ्यो नमः नैरहतेभ्यो नमामि वक्केभ्यः